रुबेल्पाल् इति संस्कृतचैनल मध्ये सर्वेषां स्वागतं। गतदिवसे हुग्लिमण्डलस्य कामारपुकुरम् इति स्थाने तत्र पन्नवाही जानद्वयोर्मध्ये प्रतिद्वन्द्विताकाले एकं यानं तत्र हरिसभा संलग्न स्थाने गह्वरे पतितं। तत्र एतेन दुर्घटनाद्वारा त्रयाणां जनानां तथा यः खलु चालक आसीत् तस्य अतीव क्षतिः संसाधिता। एतावत् कालपर्यन्तं प्रशासनिकपक्षतः आरक्षकाः समागता, परन्तु तस्य यानस्य उद्धारकार्यम् इदानीम् अपि कर्तुं न समर्थं यातं। किं भविष्यति परवर्तिनि काले आरक्षकाः अस्माकं वदिष्यन्ति एवम् उक्तवन्तः, परन्तु तत्र यानमध्ये आलुकम् इति तत्र यत् सूतम् आसीत्, इदानीं तस्य अपसारणं जायते अन्यस्मिन् एकस्मिन् याने। अनन्तरं यानस्य उद्धारकार्यं भविष्यति इति यानस्य यः खलु कर्ता व्यक्तिः स अस्माकम् उक्तवान्। परवर्तिनि काले किं भविष्यति तद् इदानीमपि न ज्ञातुं शक्यते, परन्तु एतावत् दुर्घटनाद्वारा ये खलु स्थानीयाः जनाः सन्ति ते अतीव उद्विग्नाः सन्ति परस्मिन् काले किं भविष्यति तद्विषये। न केवलम् एतत्, ते उक्तवन्तः यत् मध्ये मध्ये एव अस्मिन् स्थाने एतादृशी दुर्घटना भवति एव, अतः तेषां मनसि भय एव अस्ति। तेषां ये खलु क्षुद्राः बालिकाः सन्ति ते अनेनैव पथाः गमनागमनं कुर्वन्ति, अतः तेषाम् आशङ्का मनसि स्पष्टतया अस्माभिः अनुभूता। अतः भविष्यति यथा एतादृशी दुर्घटना न भवेत् तदर्थं प्रशासनिकानां दृष्ट्याकर्षणं ते कृतवन्तः।